ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಾಖ್ಯಾಯಾಂ ಮಾಲಿಕಾಯಾಂ ಗಣೇಶಸ್ಯ ವಿಷಯೇ ಏಕಂ ಶ್ಲೋಕಂ ಜಾನೀಮಃ. ವಕ್ರತುಂಡ ಮಹಾಕಾಯ ಕೋಟಿ ಸೂರ್ಯ ಸಮಪ್ರಭ ನಿರ್ವಿಘ್ನಂ ಕುರು ಮೇ ದೇವ ಸರ್ವಕಾರ್ಯೇಷು ಸರ್ವದಾ. एतस्य श्लोकस्य पदच्छेदः एवं भवति. वक्रतुंड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. एतस्य अन्वयं वयं पश्यामः. हे वक्रतुंड, हे महाकाय, कोटि सूर्य समप्रभ देव सर्वदा मे सर्वकार्येषु निर्विघ्नं कुरु. विघ्नानां निवारणार्थं काचित् शक्तिः भवति. तां शक्तिं वयं गणेशः इति नाम्ना पूजयामः. तस्य गणेशस्य प्रार्थना एवम् अस्ति. तस्य साकाररूपम् एवं कल्पितवन्तः. सः वक्रतुण्डः अस्ति. पुनश्च तस्य देहः महान् अस्ति. तस्य प्रभावः अथवा प्रकाशः कोटिसूर्यैः समानः भवति. तादृशदेवं वयं प्रार्थयामः. समस्तकालेषु सर्वकार्येषु निर्विघ्नं यथा भवेत् तथा सः देवः अनुग्रहं कुर्यात् इति अस्माकं प्रार्थना अत्र भवति. हे वक्रतुण्ड, हे महाकाय, कोटिसूर्यैः समाना प्रभा यस्य भवति तादृशः भवति गणेशः. हे गणेश इति संबोधना. हे देव पूज्य सर्वदा सदा मे मम सर्वकार्येषु सर्वकर्मसु समस्तकर्मसु यथा विघ्नाः न भवेयुः, निर्विघ्नं यथा विघ्नाः न भवेयुः तथा कुरु, अनुग्रहं कुरु इति भावः अत्र प्रकटितः. अत्रापि अनुष्टुप् छन्दः विद्यते. वक्रतुण्ड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. पुनः अग्रिमं श्लोकं स्वीकृत्य आगच्छामि. तावत्पर्यन्तं धन्यवादः.